येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् बिलक् ए ओङ् ऐ औच् हयवरट् लण् ञमगणनं जभै घडदश जबगडदश ख फ छ ठ त चटतौ कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। एकनिमिषम्। तृतीयोऽध्यायः द्वितीयः पादः। नन्वोर्विभाषा नन्वोर्विभाषा पुरिलुं चास्मे पुरिलुं चास्मे वर्तमाने लट् वर्तमाने लट् लटः शतृशान चावप्रथमा सामानाधिकरणे लटः शतृशान चावप्रथमा समानाधिकरणे लटः शतृशान चावप्रथमा समानाधिकरणे संबोधने च संबोधने च लक्षणहेत्वोः क्रियायाः लक्षणहेत्वोः क्रियायाः तौ सत् पुंयजोश्शानन् ताच्छील्यवयोवचनशक्तिषु चानश् ताच्छील्यवयोवचनशक्तिषु चानश् इङ्धार्यौ शत्रकृच्छ्रिणि इङ्धार्योः शत्रकृच्छ्रिणि द्विषो मित्रे द्विषो मित्रे तुयो यज्ञसंयोगे सुयो यज्ञसंयोगे अर्हः प्रशंसायाम् आक्वे तच्छीलतद्धर्म तत्साधुकारिषु आक्वेस्तच्छीलतद्धर्म तत्साधुकारिषु तृन् अलङ्क्री प्रजनोत्पतोत्पतोन्मदरुच्यपत्रपवृतुवृधु सहचर इष्णुच अलङ्क्रीनिराक्नी प्रजनोत्पतोन्मदरुच्यपत्रपवृतुवृधु सहचर इष्णुच अलङ्क्रीनिराक्नी प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृतुवृधु सहचर इष्णुच नेश्छन्दसि नेश्छन्दसि
भुवश्च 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 ग्लाजिस्तश्चक्स्नुः ग्लाजिस्थश्चक्ष्णुः ग्लाजिस्थश्चक्ष्णुः त्रसिगृधिदृशि क्षिपेः क्नुः त्रसिगृधिदृशिक्षिपेः क्नुः त्रसिगृधिदृशिक्षिपेः क्नुः शमित्यष्टाभ्यगिणुन् शमित्यष्टाभ्योऽघिनुन् शमित्यष्टाभ्योऽघिनुन् सम्पृचानुरुध रुधाङ्यमाङ्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुष परिमुह दुष द्विष द्रुह दुह युज आक्रीश विविच त्यज रज भज रज भजाति चरापचरामुषाभिहनश्च निधानतया वदतु सम्पृचानुरुधाङ्यमाङ्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीडा विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च सम्पृचानुरुधाङ्यमाङ्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च वेरी गुड वौ कलशसक्थसंस्रम्भः वौकशलसकत्थस्रम्भः वौकशलसकत्थस्रम्भः अपेचलशः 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 प्रेलपसृद्रुमथवदवसः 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 निन्दहिंसक्लिशखाद विनाश परिक्षिप परिरट परिवादि व्याभाषासूय सूयो वुयि निन्दहिंसक्लिशखाद विनाश परिक्षिप परिरट परिवादि व्याभाषासूयो वुयि निन्दहिंसक्लिशखाद विनाश परिक्षिप परिरट परिवादि व्याभाषासूयो वुयि देवि कृशोश्चोपसर्गे देवि कृशोश्चोपसर्गे देवि कृशोश्चोपसर्गे चलनशब्दार्थादकर्मकाद्युच् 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 अनुदात्ते तश्च हलादेः अनुदात्ते तश्च हलादेः अनुदात्ते तश्च हलादेः जुचङ्क्रम्य दन्द्रम्य सृगृधिज्वलशुचलशपतपदः जुचङ्क्रम्य दन्द्रम्य सृगृधिज्वलशुचलशपतपदः जुचङ्क्रम्य दन्द्रम्य सृगृधिज्वलशुचलशपतपदः क्रुधमण्डार्थेभ्यश्च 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 नयः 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 सूददीपदीक्षश्च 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 लशपतपदस्था भूवृषहनकमगमश्रीभ्य उकै लशपतपदस्था भूवृषहनकमगमश्रुभ्य उकै लशपतपदस्था भूवृषहनकमगमश्रुभ्य उकै जल्पभिक्षकुट्टलुण्टवृडशाकन् जल्पभिक्षकुट्टलुण्ठवृङ्गशाकन् जल्पभिक्षकुट्टलुण्ठवृङ्गशाकन्
टलुण्ठवृङ्गशाकन् प्रजोरिणिः प्रजोरिणिः व्रजोरिणिः व्रजोरिणिः जीदृक्षिविश्री श्रीन्वमाव्यथ जीदृक्षिविश्रीन्वमाव्यथाभ्यमपरिभूप्रसूभ्यश्च जिदृक्षिविश्रीन्वमाव्यथाभ्यमपरिभूप्रसूभ्यश्च जिदृक्षिविश्रीन्वमाव्यथाभ्यमपरिभूप्रसूभ्यश्च गृहि गृहि पतिदयिनिद्रा तन्द्रा निद्रा तन्द्राश्रद्धाभ्य आलुच स्पृहि गृहि पतिदयि निद्रा तन्द्रा श्रद्धाभ्य आलुच स्पृहि गृहि पतिदयि निद्रा तन्द्रा श्रद्धाभ्य आलुच दाधेट्सि सदोरुः दाधेट्सि शदसदोरुः दाधेट्सि शदसदोरुः सृगस्यदः क्मरच सृघस्यदः क्मरच सृघस्यदः क्मरच भञ्जमासमिदो गुरच भञ्जभासमिदो घुरच भञ्जभासमिदो घुरच धन्यवादः तृतीयाध्यायस्य द्वितीयः पादः कोऽपि वदति चेत् कृपया हस्तं प्रसारयन्तु people who want to read तृतीयाध्याय द्वितीयः पादः सुमति सुब्रमण्यन राम राम महोदय श्रूयते कि महोदय श्रूयते कर्मण्यन वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयो परिमृजापनुरोः प्रेदाज्ञः समीख्यः गापोष्टक वरतेरुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोऽग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्तारान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाक्व्यत्तद्धनुरुषु कर्मणि भृतौ न शब्द श्लोका कलह गाथा वैरचाटु सूत्र मंत्र पदेषु स्तंभशकृतोरिन् हरते धृतिनाथयो पशौ फले गृहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथाम् एजे खश नासिकास्तनयो ध्माध्वेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाब्रेलिहः परिमाने पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयो दृशितपोः उग्रं पश्ये रमन्दपानिन्धमाश्च प्रियवशे वदखच द्विषत्परयोस्तापेः वाचि यमो व्रते सर्वयोदारिसहोः सर्वकुलाभ्रकरीषेषु कषः। धन्यवादः भगिनी धन्यवादः धन्यवाद महोदय। कीर्तना सर्वयोर्दारिसहोः
सर्वकुलाभ्रकरीशेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भर्तृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वानन्तेषुडः आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्ध प्रियेषु च च्व्यर्थ्येष्वच्वौ क्रियः करणे ख्युन् कर्तरि भुवः खिष्णुच्छ्खुगण्यौ स्पृशोनुदके क्विन् ऋत्विग्दध्रक्स्रग्दिगुष्णगञ्चु युजिकृञ्चाञ्च यथादिषु दृशोऽनालोचने कञ्च सत्सुदृशद्रुहदुहयुजविदभिदच्छिदजिनीराजामुपसर्गेऽपि क्विप् भजोन्विः छन्दसि सहः वहश्च कव्यपरीशपुरीष्येषु न्युट् हव्येनन्तः पादं जनसनखनक्रमगमो विट् अदो नन्ने क्रव्ये च दुहः कब्घश्च मन्त्रेष्वेतवहोक्थशस्पुरो दाशोन्विन् अवेयजः विजुपे छन्दसि वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप्च स्थः कच सुप्यजातौ निस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्ण्ये। धन्यवादः। बहुलमाभीक्ष्ण्ये कल्याणी। बहुलमाभीक्ष्णे मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु क्विप् बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु क्रियः सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणि निर्विक्रियः दृशेः क्वनिप् राजनियुधिक्रियः सहे च सप्तम्यां जनेर्डः पञ्चम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्ग्वनिप् जीर्यते रतृन् छन्दसि लिटः कानज्वा क्वसुश्च भाषायां सदवसश्रुवः उपेयिवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ्
अभिज्ञावचने लृट् न यदि विभाषासाकाङ्क्ष्ये परोक्षे लिट् हशस्वतोर्लङ् च प्रश्ने चासन्नकाले लट्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वोर्विभाषा. वेरी गुड, धन्यवादाः. प्रथमपादः कोऽपि वक्तुम् इच्छति चेत्? वेंकटेश्वरन् गोपाल. नमस्कारं सर. प्रत्ययः परश्च आद्युतास्तश्च अनुदात्तौ सुप्पितौ गुप्ति कृभ्य सन मान भददान शान्भ्य दीर्घच अभ्यासस्य धातोः कर्मणः समानकर्तृकात् इच्छायां वा सुप आत्मनः क्यच काम्यश्च उपमानादाचारे कर्तृज्ञ सलोपश्च भृशादिभ्यो भुवि अच्वे लोप च हलः लोहितादि दाज्भ्य क्यश कष्टाय क्रमणे कर्मण रोमन्त तपोद्भ्यां वर्ति चरोः बाष्प उष्मभ्याम् उद्वमने शब्द वैर कलह अभ्र कण्व मेघेभ्यः करणे सुखादिभ्यः कर्तृवेदानायां नमो वरिवं चित्रं क्यच पुच्छभाण्ड चीवराणि. धन्यवादः सर, धन्यवादः. मीनाक्षी. राम राम राम. मुंडमिश्र श्लक्ष्ण लवण व्रत वस्त्र हलकल कृततुस्तेभ्यो णिच धातो विकाचो हलादेः क्रिया समभिहारेयं नित्यं कौटिल्ये गतौ लुपसद सर जप जभदः दशगृभ्यो भावगर्हायां सत्यापपाश रूप वीणातूल श्लोक सेना लोम कुसवर्म वर्ण चूर्ण चुरादिभ्यो णिच हेतुमति च कण्वादिभ्यो यत् कुपूधूप विच्छि पनिभ्य आयः ऋतेरियं कमेरिणिं आयादय आर्धधातुकेवा सनाद्यन्तादातवः शताशीर्लटोः सिबहुलं लेटि कास्प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतोऽनृच्छः दयायासश्च उषविदजाभ्योऽन्यतरस्यां विह्रीभृहुवां सुवच्च क्रीञ्चानुप्रयुज्यते विदां कुर्वन्ति. एक निमिषम 20 sutras Meenakshi you can tell, then Appa can tell 20, then another person can tell 20, like that. So 20 sutras in one voice. Krinchanuprayujyate liti. Solla Meenakshi solla. क्रीञ्चानुप्रयुज्यते लिटि विदां कुर्वन्तीत्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामक्रन्नितिच्छन्दसि श्लीलुङ्गी श्लेः सिच् शल इगुपधादनिटः क्षः श्लिष आलिङ्गने न दृशः निश्रीदृसृभ्यः कर्तरी चङ् विभाषाधेट्स्भ्योः कुपेश्छन्दसि नोनयति ध्वनयत्येलयद्यर्तयतिभ्यः अस्यति वक्ति ख्यातिभ्योङ् लिपिसिति ह्वश्च
आत्मनेपदेष्वन्यतरस्यां उषादिद्युताद् लिदितः परस्मैपदेषु सर्तिशास्त्यर्थिभ्यश्च इरितो वा जृस्तम्भू मृतु म्लुचु ऋचु ग्लुचु विञ्चुष्विभ्यश्च कृमृद्र रुहिभ्यश्चन्दसि चिन्ते पदः। धन्यवादः। आप श्याम सर நீங்க சொல்லுங்க। दीपजनबुध पूरितायि प्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिण्भावकर्मणोः सार्वधातुके यक् कर्तरिषप् दिवादिभ्यश्यन् वा भ्राश भ्रमु क्रमु क्लमु त्रसि त्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोण्यतरस्यां तनुकरणे तक्षः तुदादिभ्यश्यः रुधादिभ्यश्नं तनादिकृभ्यः उहु भिन्विकृण्व्योर्च कृण्व्योरच। धन्यवादः। मामी क्रियादिभ्यश्ना 81 क्रियादिभ्यश्ना स्तम्भुस्तुम्भुस्कन्भुस्कुम्भुस्कृम्भ्यः स्नुश्च हलः शनः शानझौ छन्दसि शाय जपि व्यत्ययो बहुलं लिङ्ग्या शिष्यं कर्मवत् कर्मणा तुल्य कर्मवत् कर्मणा क्रियः तपस्तपः कर्म न दुहस्नु नमां यक्षिणौ कृषि रजोः प्राचां षन् परस्मैपदं च धातोः तत्रोपपदम्। धन्यवादः। So for all the participants who heard this Ashtadhyayi from this family, Shyam family, so they are the Ashtadhyayi Parivar. Everybody in their family is studying Ashtadhyayi. They have 2 daughters, father, mother, 2 daughters. 4 people are studying Ashtadhyayi in their house. So it is a fortunate that I just asked them to come to this class, and this one they are studying Ashtadhyayi to recite. I called them to this class. So it is very fortunate that they came. We are very happy to hear their voice. So on behalf of all the Ashtadhyayi learners, we thank you for coming, and we request you any day whenever you can come, please come and do recite whatever you can recite. Meenakshi and the 2 daughters, they can always attend this class. धन्यवादः। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। धन्यवादः। राम राम राम।